ओम श्री गुरुभ्यो नमः। हरिः ओम। ओम नमो भगवते वासुदेवाय। श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं षोडशं दशकं नरनारायणावतारवर्णनं दक्षयागवर्णनं च। दक्षो विरिञ्चतनयोऽथ मनोस्तनूजां लब्ध्वा प्रसूतिमिह षोडश चापकन्याः। धर्मे त्रयोदश ददौ पितृषु स्वधाञ्च स्वाहां हविर्भुजि सतीं गिरिशे स्वध्वदंशे। मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तं नारायणं नरसखं महितानुभावम् यज्जन्मनि प्रमुदिता कृततूर्यघोषाः पुष्पोत्करान् प्रववृषुर्नुनुवुः सुरौघाः। दैत्यं सहस्रकवचं कवचैः परीतं साहस्रवत्सरतपः समराभिलव्यैः पर्यायनिर्मिततपः समरौ भवन्तौ शिष्टैककङ्कडममुन्यगतां सलीलम् अन्वाचरन्नुपदिशन्नपि मोक्षधर्मं त्वं भ्रातृमान् बदरिकाश्रममध्यवासीः। शक्रोधते शमतपोबलनिस्सहात्मा दिव्यांगना परिवृतं प्रजिघायमारं कामो वसन्तमलयानिलबन्धुशाली कान्ताकटाक्षविशिखैर्विहसद्विलासैः विद्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वां भीतस्त्वयाथ जगते मृदुहासभाजा। पीत्यालमङ्गज वसन्तसुराङ्कनावः मन्मानसन्द्विहजुषद्विमिति ब्रुवाणः त्वौ विस्मयेन परितस्तुवतामदैषां प्रादर्शयस्व परिचारककातराक्षीः सम्मोहनाय मिलिता मदनादयस्ते त्वद्भासिका परिमलैः किल मोहमापुः। दत्तान् त्वया च जगृहुस्त्रपयैव सर्वस्वर्वासि गर्वशमनीन् पुनरुर्वशीं तां दृष्ट्वोर्वशीं तव कथाञ्च निशम्य शक्रः पर्याकुलो जनिभवन् महिमावमर्शात् एवं प्रशान्तरमणीयतरावतारात् त्वत्तोऽधिको भरतकृष्णतनुस्त्वमेव। दक्षस्तु धातुरतिलालनया रजोऽन्तः नात्यादृतस्त्वयि च कष्टमशान्तिरासीत् येनौ व्यरुन्धस भवत् तनुमेव शर्वं यज्ञे च वैरपिशुने स्वसुताव्यमानीत् क्रुद्धेशमर्दितमखः सतु कृत्तशीर्षः देवप्रसादितः राधतलब्धजीवः त्वत्पूरितक्रतुवरः पुनरापशान्तिं सत्वं प्रशान्तिकर पाहि मरुत्पुरेश। इति श्रीमन्नारायणीये नरनारायण अवतारवर्णनं दक्षयागवर्णनं चेति षोडशं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ सप्तदशं दशकं ध्रुवचरितवर्णनम्। उत्तानपादनपदेर्मनुनन्दनस्य छाया बभूव सुरुचिर्नितरामपीष्टा अन्यासु नीतिरिति भर्तुरनाधृता सा त्वामेव नित्यमगतिः शरणं गता भूत्। अङ्गेऽपि दुःसुरुचिपुत्रकमुत्तमन्तं दृष्ट्वा ध्रुवः किल सुनीतिसुतोऽधिरोक्ष्यन् आचिक्षिपे किल शिशुः सुतरां सुरुच्या दुःसन्त्यजा खलु भवत् विमुखैरसूया।
त्वन्मोहिते पितरि पश्यति धारवश्ये दूरन् दुरुक्तिनिहतः सगतो निजाम्पाम् सापि स्वकर्मगति सन्दरणाय पुंसां त्वत्पादमेव शरणं शिशुवेश शंस आकर्ण्यसोऽपि भवतर्चन निश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षः सन्दृष्टनारद निवेदितमन्त्रमार्गः त्वामारराथ तपसा मधुकाननान्ते ताते विषण्णहृदयेन गरीङ्गतेन श्रीनारदेन परिसान्वितचित्तवृत्तौ हालस्त्वदर्पितमनाः क्रमवर्धितेन निन्ये कठोरतपसा किल पञ्चमासान् तावत्तपोबलनिरुच्छ्वसितेऽधिगन्ते देवार्थितस्त्वमुदयत् करुणार्द्रचेताः त्वद्रूपचित्रसनिलीनमदेः पुरस्तात् आविर्बभूविथ विभो गरुडाधिरूढः त्वद्दर्शनप्रमदभारतरङ्गितं दृग्भ्यान् निमग्नमिव रूपरसायने ते तुष्टूषमाणमवगम्य कपोलदेशे सम्पृष्टवानसि धरेण तथा धरेण तावद् विबोध विमलं प्रणुवन्तमेनम् आभाषतास्त्वमवगम्य ददीयभावम् राजञ्चिरं समनुभूय भजस्व भूयः सर्वोत्तरन् ध्रुवपतौ विनिवृत्तिहीनम् इत्युचिषित्त्वयि गदे नृपनन्दनोऽसौ आनन्दिताखिलजनो नगरीमुपेतः प्रेमे चिरं भवदनुग्रहपूर्णकामः ताते गदे च वनमादृतराज्यभारः यक्षेण देव निगते पुनरुत्तमेऽस्मिन् यक्षैस युद्धनिरतो विरतो मनुक्त्या शान्त्या प्रसन्न हृदया धनदादुपेता त्वद्भक्तिमेव सुदृढा मवृणोन्महात्मा अन्धे भवत् पुरुषनीतविमानयातः मात्रा समन् ध्रुवपते मुदितोऽयमास्ते एवं स्वभृत्य जनपालनलोलधीस्त्वं वातालयाधिपनिरुन्ति ममामयौघान् इति श्रीमन्नारायणीये ध्रुवचरितवर्णनं नाम सप्तदशं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ अष्टादशं दशकं ऋतुचरितवर्णनम् जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतः सवेन नाम तद्दोषौ व्यथितमतिः स राजवर्यः त्वत्पादे निहितमनावनङ्गतोऽभूत् पापोऽपि क्षितितलपालनाय वेनः पौराद्यैरुपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययन्यरौत्सीत् सम्प्राप्ते हितकथनाय तापसौखे मत्तोऽन्यो भुवनपतिर्न कश्चनीति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शाभाग्नौ शलभदशामनायिवेनः तन्नाशात् खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते ततङ्के त्यक्ताखे परिमथिता दधोरुदण्डात् दोर्दण्डे परिमथिते त्वमाविरासीः विख्यातः पृथुरिति तापसोपदिष्टैः सूदाद्यैः परिणुदभावि भूरिवीर्यः वेनार्द्या कबलितसम्पदन्थरित्री आक्रान्तान् निजधनुषा समामकार्षीः भूयस्तान् निजकुलमुख्यवत्सयुक्तैः
देवाद्यैः समुचितचारुभाजनेषु अन्नादीनभिलषितानि यानि तानि स्वच्छन्दं सुरभितनो मधुदुहस्त्वम् आत्मानै यजति मखैस्त्वयित्रिधामन्नारब्धे शततमवाजिमेधयागे स्पर्धालुशतमखयेत्यनीचवेषः कृत्वा तनयात् पराजितोऽभूत् देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौ तं मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवे क्रतोः समाप्तौ साक्षात् त्वं मधुरिपुमैक्षथा स्वयं स्वम् तद्दत्तौ वरमुपलभ्य भक्तिमेकां गङ्गां देवि हितपतः कदापि देव सत्रस्थं मुनिनिवहं हितानि शंसन् ऐक्षिष्ठासनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखोदितं दधानः स्वात्मानं स्वयमगमो वनान्तसेवी तत्तादृक्पृथुवपुरीश सत्वरं मे रोगौघं प्रशमय वातके वासिन् इति श्रीमन्नारायणीये पृथुचरितवर्णनं नाम 18 दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ 19विंशं दशकं प्राचेदसकथानुवर्णनम् पृथोस्तु नप्ता पृथुधर्मकर्मटः प्राचीनबर्हिर्युवतौ शतधृतो प्रचेदसो नाम सुचेदसः सुतान् अजीजनत्वत्करुणाङ्कुरानिव पितुः सिसृक्षा निरतस्य शासनात् भवत्तपस्याभिरता दशापिते पयोनिधिं पश्चिममीद्य तत्तटे सरोवरं सन्तदृशुर्मनोहरं तदा भवत्तीर्थमिदं समागतः भवो भवत्सेवकदर्शनादृतः प्रकाशमासाद्य पुरः प्रचेतसाम् उपादिशद्भक्ततमस्तवस्तवम् स्तवञ्च बन्धस्तममी जलान्तरे भवन्तमासे विशतायुतं समाह भवत्सुखास्वादरसादमीष्वियान् बभूव कालो ध्रुववन्न तपोभिरेषामतिमात्रवर्धिभिः स यज्ञहिंसा निरतोऽपि पावितः पितापि तेषां कृतयातनारत प्रदर्शितात्मा भवदात्मताययौ कृपाफलेनैव पुरः प्रचेतसां प्रकाशमागाः पदगेन्द्रवाहनः विराजिचक्रादिवरायुधांशुभिः भुजाभिरष्टाभिरुतञ्चितद्युतिः प्रचेतसां तावदया च तामपि त्वमेव कारुण्यभराध्वरानताः भवद्विचिन्तापि शिवाय देहिनां भवद्वसौ रुद्रनुतिश्च कामदा अवाप्य कान्तान् तनयां महीरुहां तया रमद्वन्दशलक्षवत्सरीं सुतोस्तु दक्षो ननु दक्षिणाश्च मां प्रयास्यथेति न्यगतो मुदैवतान् ततश्च ते भूतल रोधिनस्तरून् वृथा दकन्दो द्रुहिणेन वारिताः द्रुमैश्च दत्तान् तनयामवाप्यतां त्वदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षं च सुतं कृताध्वराः प्रचेदसो नारदलब्धया धिया अवापुरानन्दपतन् तथावितः त्वमीशवातालयनाथ पाहि माम् इति श्रीमन्नारायणीये प्राचेतसकथानुवर्णनं नाम
एकोनविंशं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ विंशतितमं दशकं ऋषभयोगीश्वरचरितवर्णनम्। प्रियव्रतस्य प्रियपुत्रभूतात् आग्निध्रराजादुदितो हि नाभिः त्वां दृष्टवानिष्टतमिष्टिमध्ये तवैव तुष्ट्यै कृतयज्ञकर्म अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञस्वतुल्यं सुतमध्यमानः स्वयं जनिष्येऽहमिति ब्रुवाणः तिरोधता बर्हिषि विश्वमूर्ते नाभिप्रियायामथ मेरुदेव्यां त्वमंशदो भूरिषभाभिधानः अलोकसामान्यगुणप्रभावप्रभाविता शेषजनप्रमोदः त्वयि त्रिलोकीभृतिराज्यभारं निधाय नाभिः सह मेरुदेव्या तपोवनं प्राप्य भवन्निषेवी गतः किलानन्दपदं पतन्ते इन्द्रस्त्वदुत्कर्षकृतादमर्षात् ववर्षनास्मिन्न जनाभवर्षे यदा तदा त्वन्निजयोगशक्त्या स्ववर्षमेन तथा सुवर्षं चिदेन्द्रदत्ताङ्कमनीं जयन्ते अथोद्वहन्नात्म रताशयोऽपि अजीजनस्तत्र शतन्तनूजान् येषां क्षितीशो भरतोऽग्रजन्मा न वा भवन् योगिवरान् न वान्ये त्वपालयन् भारतवर्षखण्डान् सैका त्वशीतिस्तव शेषपुत्राः तपोबलात् भूसुरभूयमीयुः उक्त्वा सुदेभ्योऽथ मुनीन्द्रमध्ये विरक्तिभक्त्यन् विदमुक्तिमार्गं स्वयं गतः पारमहंस्य वृत्तिम् अथा जडोन्मत्तपिशाचचर्यां परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचार कृत्स्नां महीमहीनात्मरसाभिलीनः शयुव्रतङ्गो मृगकाकचर्यां चिरञ्चरन्नाप्यपरं स्वरूपं दवाहृदाङ्गः कुटकाचले त्वं तापान् ममापाकुरु वातनाथ इति श्रीमन्नारायणीये ऋषभयोगीश्वरचरितवर्णनं नाम विंशतितमं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ एकविंशतितमं दशकं जम्बूद्वीपादिषु भगवदुपासना प्रकारवर्णनम्। मध्योद्भवे भुव इलावृतनाम्नि वर्षे गौरी प्रधानवनिता जनमात्रभाजी शर्वेण मन्द्रनुदिभिः समुपास्यमानं सङ्कर्षणात्मकमधीश्वर संश्रये त्वां भद्राश्वनामक इलावृतपूर्ववर्षे भद्रश्रवोभिर्ऋषिभिः परिणूयमानं कल्पान्धगूढनिगमोद्धरणप्रवीणं ध्यायामि देवहयशीर्षतनुं भवन्तं ध्यायामि दक्षिणगदे हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमाणम् उत्तुङ्गशान्तधवलाकृतिमेघशुद्धज्ञानप्रदन्नरहरिं भगवन् भवन्तं वर्षे प्रतीचिललितात्मनि केतुमाले लीलाविशेषललितस्मितशोभनाङ्गं लक्ष्म्या प्रजापतिसुतैश्च निषेव्यमाणं तस्याः प्रियाय धृतकामतनुं भजे त्वाम् रम्ये ह्युतीचि खलु रम्यकनाम्नि वर्षे तद्वर्षनाथमनुवर्य सपर्यमाणं भक्तैकवत्सलममत्सरहृत्सुभान्तं मत्स्याकृतिं भुवननाथ भजे भवन्तं वर्षं हिरण्मयसमाह्वय मौतराहम्
आसीनमद्रिधृति कर्मठकामठाङ्गं संसेवते पितृगणप्रवरोर्यमायं तन्त्वां भजामि भगवन् परिचिन्मयात्मन् किञ्चोत्तरेषु कुरुषु प्रियया धरण्या संसेवितो महितमन्त्रनुदिप्रभेदैः दंष्ट्राग्रघृष्ट घनभृष्ट गरिष्ठ वर्ष्मा त्वं पाहि विज्ञनुदयज्ञवराहमूर्ते यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिराम परमाद्भुतरूपशाली रामात्मकः परिलसन् परिपाहि विष्णो श्रीनारदेन सह भारतखण्डमुख्यैः त्वं साङ्ख्ययोगनुदिभिः समुपास्यमानः आकल्पकालमिह साधु जनाभिरक्षी नारायणो नरसखः परिपाहि भूमन् लाक्षीर्घरूपमहिषाल्मल इन्दुरूपं द्वीपे भजन्ति कुशनामनिवह्निरूपं क्रौञ्चे पुरूपमथ वायुमयं च शाके त्वां ब्रह्मरूपमपि पुष्करनाम्नि लोकाः सर्वैर्ध्रुवादिभिरुडुप्रकरैर्ग्रहैश्च पुच्छादिकेष्ववयवेष्वपि कल्प्यमानैः त्वं शिंशुमारवपुषा महतामुपास्यः सन्ध्यासुरुन्धिनरकं मम सिन्धुशायिन् पातालमूलभुविशेषतनुं भवन्तं लोलैककुण्डलविराजिसहस्रशीर्षं नीलाम्बरं धृतकलं भुजगाङ्गनाभिः जुष्टं भजे हरगतान् गुरुगेहनाथ इति श्रीमन्नारायणीये जम्बूद्वीपादिषु भगवदुपासना प्रकारवर्णनं नाम एकविंशतितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ द्वाविंशतितमं दशकम् अजामिलोपाख्यानम् अजामिलो नाम महीसुरः पुरा शरन् विभो धर्मपदान् गृहाश्रमे गुरोर्गिरा काननमेत्य धृष्टवान् सुधृष्टशीलाङ्कुलटामताकुलां स्वतः प्रशान्तोऽपि तथा कृताशयः स्वधर्ममुत्सृज्य तया समारमन् अधर्मकारी दशमी भवन् पुनः दधौ भवन्नामयुते सुते रतिम् समृत्युकाले यमराजकिङ्करान् भयङ्करां स्त्रीनभिलक्षयन् धिया पुरामनाक्त्वत्स्मृतिवासनाबलात् जुहावनारायणनामकं सुतम् दुराशयस्यापि तथा त्वनिर्गतत्वदीयनामाक्षरमात्रवैभवात् पुरोभिपेदुर्भवतीयपार्षदाः चतुर्भुजाः पीतपटा मनोरमाः अमुञ्ज सम्पाश्य विकर्षतो भटान् विमुञ्जतीत्यारुरुधुर्बलादमी निवारितास्ते च भवज्जनैस्तदा तदीयपापन्निखिलन्यवेदयन् भवन्तु पापानि कथन्तु निष्कृते कृते विभो दण्डन नमस्ति पण्डिताः न निष्कृतिः क्यु विदिता भवादृशाम् इति प्रभो त्वत्पुरुषा भभाषिरे श्रुतिस्मृतिभ्यो विहिता व्रतातयः पुनन्ति पापन्न लुनन्ति वासनाम् अनन्तसेवा तु निकृन्दिति द्वयीम् इति प्रभो त्वत्पुरुषा भभाषिरे अनेन भो जन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता यदग्रहीन्नाम भयाकुलो हरेः
इति प्रभो त्वत्पुरुषाभभाषिरे नृणामबुद्ध्याभिमुकुन्दकीर्तनं दहत्यघौघान् महिमास्य तादृशः यथग्रहीन् यदग्रहीन् यथाग्रहीरेतांसि यतौषधं गतान् इति प्रभो त्वत्पुरुषाभभाषिरे यदाग्निरेतांसि यथौषधं गतान् इति प्रभो त्वत्पुरुषाभभाषिरे इति हृदैर्याम्य भटैरपाश्रिते भवद्भटानां जगणे तिरोहिते भवत्स्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवत्पठैरसौ स्वकिङ्करावेदन शङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्यान् शिशिक्षतुच्चकैः सदेव वातालय नाथ पाहि माम् इति श्रीमन्नारायणीये अजामिलोपाख्यानं नाम द्वाविंशतितमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ त्रयोविंशतितमं दशकं दक्षचरितवर्णनं चित्रकेतूपाख्यानं च प्राचेतसस्तु भगवन्नपरो हि दक्षः त्वत्सेवनौ व्यथितसर्गविवृद्धिकामः आविर्बभूवि ददतालसदष्टबाहुः तस्मै वरं दधितथाञ्च वधूमसिग्ने तस्यात्मजास्त्वयुतमीश पुनः सहस्रं श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासमृषये समुमोच शापं भक्तोत्तमस्त्वृषिरनुग्रहमेव मेने षष्ट्या तदो दुहितृभिः सृजतः कुलौघान् दौहित्रसूनुरथ तस्य स विश्वरूपः त्वत्स्तोत्रवर्णितमजापयदिन्द्रमाजौ देवत्वदीयमहिमा खलु सर्वजैत्रः प्राक्षूरसेन विषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरसप्रभावात् लब्ध्वैकपुत्रमथ तत्र हते सपत्नी सङ्गैरमुह्यदवशस्तव माययासौ तन्नारदस्तु सममङ्गिरसाधयालुः सम्प्राप्य तावदुपदर्श्य सुतस्य जीवं कस्यास्मि पुत्र इति तस्य गिरा विमोहं त्यक्त्वा त्वदर्चनविधौ नृपतिन्ययुङ्क्त स्तोत्रञ्च मन्त्रमभिनारदतोऽथ लब्ध्वा तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतितां सहि सप्तरात्रे लब्ध्वाप्यकुण्ठमतिरन्वभजद्भवन्तं तस्मै मृणालधवलेन सहस्र शीर्ष्णा रूपेण बद्धनुदिसिद्धन् गुणावृतेन प्रादुर्भवन्न चिरतो नुदिभिः प्रसन्नः दत्त्वात्मतत्त्वमनुगृह्य तिरोधधाथ त्वद्भक्तमौलिरथ सोऽपि च लक्षलक्षं वर्षाणि हर्षुलमना भुवनेषु कामं सङ्गापयन् गुणगणं तव सुन्दरीभिः सङ्गातिरेकरहितो ललितञ्चचार अत्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं सरूप्य गिरिमाप्यमहत्समाजे निःशङ्कमङ्गकृतवल्लभमङ्गजारिं तं शङ्करं परिहसन्नु मयाभिषेपे निःसम्भ्रमस्त्वयमयाचितशापमोक्षः वृत्रासुरत्वमुवगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनैः समरे विचित्रं शत्रोरभिभ्रममपास्य गतः पतन्ते
त्वत्सेवनेन धिदिरिन्द्रवधूत्यतापि तान् प्रत्युतेन्द्रसुकृतो मरुतोऽभिलेपे दुष्टाशयेऽपि शुभदैव भवन्निषेवा तत्तादृशत्वमवमां पवनालयेश इति श्रीमन्नारायणीये दक्षचरितं चित्रकेतूपाख्यानं चेति त्रयोविंशतितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते।